वो लाइव देखो लगा था ना, इशारा करो। अयिमान्याः कार्यक्रमम् अमुं पश्यन्तु विविधशास्त्रनिष्णाताः वरिष्ठाः आचार्याः भवद्भ्यः सर्वेभ्यः स्वकीयां नमोवाचं विसृज्य संस्कृतशास्त्राणां प्रचारप्रसाराय बद्धादरेभ्यः एतादृशकार्यक्रमस्य संयोजकेभ्यः सर्वेभ्यः प्रबन्धसदस्येभ्यः कार्तज्ञं समर्पयामि। यदस्मिन् कार्यक्रमे ममापि नाम गृहीतं भवद्भिः। इतः प्राक् व्याख्यानत्रयं भवद्भिः श्रुतमेव, तत्रापि विशिष्य ब्रजभूषण ओझा महाशयैः प्रदत्तं विशिष्टं विशुद्धं शास्त्रीयं सहजं च व्याख्यानं वस्तुतो अभिवन्द्यमासीत्। व्याख्यानरसास्वाद संतृप्तानां भवतां समक्षं किमहं वदेयम्। नाहं तथा विद्वान्, तथापि एतद्व्याजेन शास्त्रचर्चा भवेत्, शास्त्रस्य प्रचारः प्रसारः स्यादिति मनसि निधाय किमपि वक्तुमुत्सहे। मान्याः, ज्ञानं भवति द्विविधं, शाब्दिकम् आनुभविकं च। तत्र आनुभविकमेव ज्ञानं कल्याणकं भवति, शाब्दिकं ज्ञानं तु मन्ये काव्यशास्त्र विनोदायैव। अद्यत्वे तु योगाभ्यासादिरहितानां कथं भवेत् आनुभविकं ज्ञानं? किं सत्यं किम् असत्यं, किं यथार्थम् अयथार्थं वेति कवयो तत्र मोहिताः भवन्ति। विविधशास्त्रबद्धादराः विद्वांसः स्वपरम्पराशास्त्रं यथावद् विज्ञाय तस्य निर्वचनं कुर्वन्ति। यः तथा कर्तुं समर्थः स एव विद्वान्। एवं विविधशास्त्रपरम्परा प्राप्तं सिद्धान्तं खण्डयितुं न कोऽपि समर्थः, न च स अपेक्षितोऽपि। अतः अस्मत् शास्त्रे कस्य विषयविशेषस्य चिन्तनं किमाकारकं, तत् स्वरूपं किमिति विशेषरूपेण प्रतिपाद्यं भवति। तदनुरूपमेव मह्यं निर्धारिते विषये स्फोट विमर्श इति विषये वैयाकरणानां किमभिमतं, किं स्वरूपकः सः स्फोटः, कथं तस्य स्थापना, किञ्च प्रमाणं, कथं तस्याश्रयणम् इत्यादयः पक्षाः प्राधान्येन विवेच्य विषयाः भवन्ति। तदेव संक्षेपेणाद्य प्रस्तौमि। मान्याः, भवन्तः जानन्त्येव, व्याकरणं नाम व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः, येन तद्व्याकरणम् इति लक्षणदिशा शब्दशास्त्रं व्याकरणं भवति। तत्र व्याकरणे शब्दस्य किं स्वरूपं, कोऽयं शब्दः इति चेत् स्फोट नामकः शब्द एव अंगीक्रियते। तत्रेयं प्रतिज्ञा स्फोटः शब्दः तदेव ब्रह्म, ततो जगदेतद् विवर्तते। जगतः उपादानं स्फोटात्मकः शब्द एवेति वैयाकरणानां भवति सिद्धान्तः। संसारेऽस्मिन् धर्मार्थ काम मोक्ष रूपेषु पुरुषार्थ चतुष्टयेषु मोक्ष एव परम पुरुषार्थः, तस्य नित्यत्वात्। स च मोक्षः कथं स्यात् इत्यत्र वदति भगवती शब्दात्मिका श्रुतिः। तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अयनाय। अनुवदति च स्मृतिः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरमिति। एवं श्रुति स्मृति प्रामाण्यात् तमिति पदेन ब्रह्मणोर्ग्रहणम्। तस्मात् स परम पुरुषार्थ रूपो मोक्षो ब्रह्म तत्वज्ञानात् भवति। तच्च ब्रह्म किमेति जिज्ञासायां प्रज्ञानं ब्रह्म इति ऋग्वेदेन, अहं ब्रह्मास्मीति यजुर्वेदेन, तत्त्वमसि इति सामवेदेन, अयमात्मा ब्रह्म इति अथर्ववेदेन चोक्तं समेषां देहधारिणां अंतःकरणे देशे अवस्थितं प्रत्यक्षचैतन्यमिति ऋषीणाम् आचार्याणां शिष्टानां च अभिमतम्। तच्चेदं ब्रह्म अद्वितीयं सत्यज्ञान स्वरूपं देश काल वस्तु परिच्छेद रहितं
अनंतम अर्थात नित्यम व्यापकं चेति एकमेवाद्वितीयं ब्रह्म सत्यं ज्ञानम अनंतम ब्रह्म इत्यादि वेदांत वाक्यैः उपदिष्टम्। तस्यैव ब्रह्मणो विवर्त रूपम अर्थात मिथ्या अन्यथा भाव रूपम कार्यम प्रपंच भूतम जगदिदम जगतो विवर्तोपादान कारणम ब्रह्मेति यतो वा इमानि भूतानि जायन्ते इत्यादि छान्दोग्य श्रुतिभिः निर्देशितम्। उक्त वेदांत वाक्येषु उपदिष्टं प्रत्यक्ष चैतन्याभिन्नं ज्ञान स्वरूपं नित्यं व्यापकं यद् ब्रह्म तच्च शब्दात्मकं शब्द स्वभावकम् इति। एतेन ब्रह्म तत्त्वञ्च शब्द तत्त्वात् अभिन्नं ब्रह्म शब्दयोः ऐक्यात् इति वैयाकरणानां सिद्धान्तः इत्यहं मन्ये। तस्य शब्द स्वभावकस्य शब्द तत्त्वात् अभिन्नस्य ब्रह्मणः रज्जु सर्पैव स्वप्न विषयैव अज्ञानमूलकं विवर्तकार्यं वाच्यवाचक भेद रूपेण प्रतिभाषितं घट पदाद्यर्थ रूप जन्मादि विकारकं समस्तमिदं प्रपंचात्मकं जगत् विवर्तते। तस्मात् शब्द एव ब्रह्म शब्दादेव सर्वप्रभव इत्यत्र किं मानम् इति चेत् श्रुति स्मृतिरेव प्रमाणम् अत्र दृश्यते। तद्यथा वागेव विश्वा भुवनानि जज्ञे इति माण्डूकोपनिषदः ओम इत्येतदक्षरमिदं सर्वं वाचो हवाक् छान्दोग्योपनिषदः सभूरिति व्याहरत् भूमिम् असृजत् इति तैत्तरीयोपनिषदः श्रुतिरूपाणि वाक्यानि भूरिति वै प्रजापति आत्मानम् अजनयत् इति शतब्राह्मण वचनानि सर्वेषां तु सनामानि कर्माणि च पृथक् पृथक् वेद शब्देभ्य एवादौ पृथक् संस्थाश्च निर्ममे इति मनुवचनादीनि च शब्द ब्रह्म तत्त्वमेव निर्दिशन्तीति सूक्ष्मेक्षिकया पर्यालोचनेन ज्ञायते। किंच वागेवार्थं विहितं संतनोति वागेवार्थं पश्यति वागेवार्थं ब्रवीति इत्यादि श्रुतिभिः शब्दस्य जगत्कारणता प्रतिपादिता वर्तते। किंच एतदेव ब्रह्म वाग्व्यञ्जकत्वेन यद्वाचा नभ्युदितं येन वाक् अभ्युदते तदेव ब्रह्म तत्त्वं विद्धि नेदं यदिदमुपासते इति केनोपनिषदा ब्रह्मपदेन शृणोति य इमं स्फोटं सुप्ते श्रोत्रे च शून्यदृक् येन वाग् व्यज्यते तस्य व्यक्तिराकाशमात्मना इति भागवतेन परमात्मपदेन ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति इति गीतया ईश्वरपदेन प्रतिपादितमस्ति। इत्थं स्फोटात्मकस्य शब्द ब्रह्मणः प्रामाण्यं श्रुतिस्मृति सिद्धम् इत्यत्र नास्ति संदेहावसरः। तत्तर्हि कोऽयं स्फोटः शब्द ब्रह्मात्मक इति चेत् श्रूयताम्। शब्दो द्विविधः नित्यः कार्यश्च तत्र प्रज्ञानं ब्रह्म इति दिशा संबंधादि भेद विकल्पातिक्रांतम् अप्रभिव्यक्त स्वरूपम् अन्तः सन्निविष्टम् प्रत्यक्ष चैतन्याभिन्नं यदेकं नित्यं च शब्द स्वरूपम् तत् सूक्ष्मम्। तदानीं शब्दो अर्थः संबंधस्य सत्याख्यो बुद्धि व्यतिरिक्तो अभिन्नाकारः सर्वे वर्णाः व्यपगत भेदाः बौद्धाः तेषां बहिः प्रदेशां संबोधो न भवति। स च प्रथमो शब्दः नित्यः परं तयेव बुद्धिस्था बुद्ध्या प्राणे समर्पिताः सूक्ष्म वर्णाः प्राणव्यापारनुगृहीता स्थानकरणेभ्यो विवृताः स्थूलवर्णाकारोपग्रहेण व्यक्ताः क्रमभेदवन्तो वाच्यवाचक तत्संबंध भेदमापन्ना भिन्नतया यदा प्रतिभाषन्ते तदिदं भवति शब्दस्य द्वितीयं स्वरूपं स्थूलभूतं व्यक्तं तच्च कार्यरूपम्। इत्थं श्रोत्रेन्द्रियेण यो गृह्यते स ध्वनिरूपः शब्दः लोके शब्दपदेन व्यपदिश्यते। नित्यो हि यः स्फोटाख्यः सचेतनो नित्यो विभुश्च अनेन ध्वनिना अभिव्यज्यते। तद्यथा घट इत्याकारके स्फोटे अभिव्यंजनीये घकाराकार टकाराकार रूपाश्चत्वारो ध्वनयः प्रत्येकम् अभिव्यंजकाः भवन्ति। तत्र घकारस्तादृशं स्फोटम् अस्फुटं विनक्ति अकारः स्फुटं टकारः स्फुटतरम् अन्त्यो अकारः स्फुटतमम्। एवं प्रकारेण ध्वनिभिः घटरूप स्फोटो अभिव्यज्यते। अतएव स्फुट्यते ध्वनिना अभिव्यज्यते इति कर्म व्युत्पत्त्या स्फोट शब्दस्य निर्वचनं संगच्छते।
किंच स्फोट शब्दस्य द्वितीयः विग्रहः स्फुटत्यर्थो अनेन इति करणव्युत्पत्त्या अस्य स्फोटात्मक शब्दस्य अर्थ विषयक बोधजनकत्वेन अर्थ निरूपित शक्त्याश्रयत्वं लभ्यते। एतच्च शब्दार्थं प्रतिपद्यामहे इति अनुभव सिद्धस्य अर्थ विषयक बोधजनकत्वस्य वृत्त्याश्रयत्वस्य वा अन्यथा अनुपपत्त्या नित्यो घटादि रूपः स्फोटः कल्प्यते। अयमेव स्फोटात्मकः शब्दः वैयाकरणानाम् अन्वाख्ये विषयः। यतो हि ध्वनिना एवार्थबोधे न निर्वाहः ध्वनि रूप वर्णानाम् उच्चारित प्रध्वंसत्वेन ध्वनि समुदायस्य असंभवे अर्थ निरूपिता शक्ति आश्रयहीना स्यात्। प्रत्येकात् ध्वने अर्थबोधे तु बोधावृत्ति ध्रुवं प्रसज्येत, तस्मात् स्फोटाश्रयणमेव शरणं वर्तते इति शाब्दिकानाम् अभिमतम्। मन्ये इदानीं व्याकरणस्य योऽयं विषयः स च अत्यन्तं गभीरः। कदाचित् सामान्य जनानां कृते यदि असौविध्यं स्यात् तर्हि तथाविध हिंदी भाषायामपि सारांश रूपेण किमपि वक्तुमीहे। व्याकरण शास्त्र में जिस शब्द की हम बात करते हैं वह शब्द नित्य शब्द है। वह वाक रूप शब्द अपने वाणी के 4 स्वरूपों में विभक्त होते हुए परापश्यंती मध्यमा वैखरी के रूप में जो हमें वाणी के 4 भेदों में उपलब्ध होता है, उसमें वैयाकरण मध्यमा नाद द्वारा स्फुटित जो शब्द है उसे स्फोट के नाम से जानते हैं, उसे स्फोट का व्यवहार करते हैं। इस तरह परापश्यंती इसका विभाग हम चर्चा करेंगे जो ब्रह्म पद से जाने जाते हैं। हमारे व्याकरण की स्थिति में जब शब्द को हम उस रूप में देखते हैं कि एक तो कंठ तालवादि से जो उच्चरित होता है, जो लोक में शब्द के द्वारा व्यवहृत होता है, ये वाणी जो है वो शब्द के रूप में गिना जाए अथवा इसके अतिरिक्त और कोई वर्ण है और वह वर्ण है, शब्द है, पद है, तो कैसा है, उसे स्फोट क्यों नाम दिया गया, उससे संसार की अभिव्यक्ति कैसे होती है और उसमें श्रुति का क्या प्रमाण है। तो अभी तक के श्रुति के वाक्यों के द्वारा मैंने ये प्रमाणित किया कि वाणी रूपी जो यह शब्द ब्रह्म है उसमें श्रुति प्रमाण है और स्मृति प्रमाण है। इन दोनों प्रमाणों के द्वारा वाणी को, शब्द को ब्रह्म के रूप में स्थापित किया जा चुका है। इसीलिए यह जो नित्य शब्द है वही वैयाकरणों का अन्वाख्य विषय है। इसी की चर्चा हम वैयाकरण लोग करते हैं, न कि कंठ तालवादि से जो उच्चरित ध्वनि रूप में अभिव्यक्त जो लोक में वैखरी वाक्य के द्वारा शब्द का प्रयोग होता है उसे वैयाकरण शब्द के रूप में जानते हैं। उसी बात को लिखते हैं, अस्यैव शब्दस्य अनुशासनम व्याकरणस्य साक्षात् प्रयोजनम तस्य साधु साधु प्रयोगेन धर्माधर्म निर्णय क्षमस्य व्याकरण निबंधस्य चिकीर्षितत्वात्। शब्दानाम् अनुशासनम व्याकरणस्य साक्षात् प्रयोजनम इति चिकीर्षिते प्रथमं शब्दः कः यस्य अनुशासनम उपक्रांतम् इति प्रश्ने भगवान् भाष्यकारः शब्दार्थयोः अन्योन्याध्यास मूलक तादात्म्येन गौ इति विज्ञाने अभेदेन प्रतिभासमानेषु शब्दाकृति जाति द्रव्य गुणक्रियासु शब्द स्वरूपा विवेकात् स्वयं समाधान मुखेन शब्दस्य स्वरूपं वक्ति येनोच्चारितेन शासनालांगुद ककुर्गुद विशालिनां संप्रत्यो भवति सशब्दः अथवा प्रतीत पदार्थ को लोके ध्वनि शब्द इत्युच्यते। भाष्यकारेण उपस्थापितेऽस्मिन् लक्षणद्वये प्रथमं येनोच्चारितेन इत्यादिना शब्दस्य स्फोटात्मकं यन्नित्यम् एकं ब्रह्म पदवाच्यं तत्स्वरूपं प्रतिपादितं वर्तते स एव वाचकः। द्वितीयस्य तावत् अथवा प्रतीत पदार्थक इत्यादिना यत् प्रतिपादितं तद्ध्वन्यात्मकं शब्द स्वरूपं स्फोटस्य अभिव्यंजकं वर्तते। इत्थं ध्वनि व्यंग्यत्वे सति अर्थ विषयक बोधजनकत्वम् इति लक्षणं पर्यवस्यति। स्फोटस्य एतत् तावत् लक्षणं तटस्थ लक्षणमेव बोध्यम्। एतद् द्विविध लक्षणकं भाष्यम् उपक्रम्य एव व्यंजकं व्यंग्यं च द्विविधं शब्द स्वरूपं विश्लेषितम् आचार्य भर्तृहरिणा स्वकीये वाक्यपदीये द्वावुपादान शब्देषु इत्यादिना। तद्यथा
द्वावुपादान शब्देषु शब्दौ शब्दविदो विदुः एको निमित्तं शब्दानाम अपरोर्थे प्रयुज्यते इति। अर्थात शब्दविदः उपादान शब्देषु द्वौ शब्दौ विदुः एकः शब्दानां निमित्तम् अपरः अर्थे प्रयुज्यते इति तात्पर्यम्। ध्यानं दातव्यम्। अत्र उपादान शब्दः उपादीयते, विवृत्यते, गृह्यते अर्थो येन इति करण साधनेन शब्द एवार्थ रूपेण विवर्तते। यथा रज्जुरेव सर्प रूपेण विवर्तते, अतो यथा सर्प विवर्तोपादानं रज्जुः तथैव अर्थोपादानं शब्दः इति। अत्र इयं शंका न कर्तव्या कि यत्र यत्र विषम कार्यापत्तिः तत्र विवर्तो भवति, यथा सुक्तिकायाः रजतम् इत्यादि। परं गामुच्चारय इत्यत्र वाच्यवाचकयोः उभयोः स्वरूपतया एकरूपत्वात् कथं विवर्तोपादानमिति तादृशस्थले उपादीयते श्रोत्रादिना ज्ञायते यदिति कर्मसाधनं बोध्यम्। परं करणसाधनेनैव व्यङ्ग्यव्यञ्जकयोः उभयोपरि संग्रहे बाहुल्कात् कर्मलिट्युट्कल्पनं क्लिष्टकरं प्रतिभातीति। अस्तु तावत् अत्र दृश्यते इत्थमत्र उपादान शब्देन वाचकः शब्दः द्विविधः, बाह्यः आन्तरश्च। तत्र श्रोत्रग्राह्यो लोके दर्शनान्तरे च शब्दत्वेन प्रसिद्धो वैखरी रूपः प्रथमः, स च वैयाकरण सिद्धान्ते स्फोटकस्य व्यञ्जक इष्यते। द्वितीयश्च तावत् श्रवणागोचरो मनोमात्रगोचरः ध्वनि व्यतिरिक्तो व्यङ्ग्यः स्फोटाख्यः स एव साक्षात् अर्थस्य वाचकः वैखरी वाक् ध्वनि रूप शब्दः स्फोट व्यञ्जनेन परम्परया वाचको भवति। अत्रायम् अभिप्रायः वैखरी वागात्मकः शब्दो न साक्षात् अर्थं बोधयति, अपितु स्व स्फोट प्रकाशन द्वारा अर्थं बोधयति इत्युभयोः व्यञ्जक भावः सिद्ध्यति। तत्र वैखरी स्फोटयोर्विषये केचन तावत् इमौ द्वौ भिन्नौ, केचन तावत् बुद्धिभेदात् भिन्न इत्याहुः। परं वस्तुतो अभेद एवास्ति, केवलं व्यङ्ग्यव्यञ्जक भावात्मक कार्य कारण भावेन कल्पितो भेदो वर्तते। तत् कथमिति चेत् कथयति आचार्य भर्तृहरिः। अरणिस्थं यथा ज्योतिः प्रकाशान्तर कारणं तद्वत् शब्दोऽपि बुद्धिस्थः श्रुतीनां कारणं पृथगिति। अत्रेदं तात्पर्यं यथा अरणिस्थं समीकाष्ठ मध्यवर्ती ज्योति वर्तमान चक्षुष अगोचरम अव्यक्तम मंथनेन प्रादुर्भूतं बहिः चक्षुषा समुपलभ्यते नान्यः, तथैव वक्तुर्हृदये श्रवणाविषयः स्फोटाख्यः ज्ञानरूपेव शब्दः विवक्षा प्रयत्नेन समीरितो बह्निज्वालेव ऊर्ध्वं समुल्लसितः कंठ आदिस्थानेषु वायुप्रेरितेन वर्णादिध्वनिरूपेण विवर्तमानो बहिश्रोतृभिः श्रवणेन उपलभ्यते नान्यः च। इत्थम् आन्तरबाह्ययोस्तयोः शब्दयोः अभेदेपि हृदयस्थस्य अव्यक्तस्य कारणत्वं बहिश्रोतृभिः श्रूयमानस्य वैखरी रूपस्य कार्यत्वं व्यक्ताव्यक्ताद्यवस्थाभेदात् वक्तृश्रोतृबुद्धिभेदाद् वा भेदम् उपचर्य कार्यकारण भावो तत्र भवति। अत्र इदं न आशंकनीयं यत् समानाधिकरणयोरेव घटप्रदीपयोः व्यङ्ग्यव्यञ्जक भावः दर्शनात् व्यधिकरणयोः बाह्यन्तरयोः ध्वनिशब्दयोः व्यङ्ग्यव्यञ्जक भावः कथं स्यात् इति। तात्पर्य ये कहना चाहते हैं कि आंतर स्थित जो ज्ञान रूपात्मक जो शब्द है हृदय प्रदेश में मध्यमानादाभिव्यंग और वैखरी वाक जो है जो कंठ तालवादि से उच्चरित है, तो दोनों का स्थान भिन्न है। ऐसी भिन्न स्थिति में परस्पर व्यंग्य व्यंजक भाव का बोध कैसे हो सकता है, जबकि सामान्यतया यह सिद्धांत है कि व्यंग्य व्यंजक भाव का जो स्वरूप होता है वो समानाधिकरण में ही रहने पर होता है। जैसे घट और दीपक दोनों जब समानाधिकरण में एक स्थान पर हो तो वहां पर में व्यंग्य व्यंजक भाव होता है। तो यह आंतरिक जो शब्द है उसका व्यंजक यह बाह्य ध्वनि कैसे होगा, इस तरह की आशंका को ध्यान में रखते हुए कहते हैं कि ऐसी आशंका ठीक नहीं है, क्योंकि यह जो व्यंग्य व्यंजक भाव का जो स्वरूप देखा जाता है जो समानाधिकरण में होता है ये मूर्त वस्तुओं के लिए होता है। इसीलिए मूर्त वस्तु में यह व्यवहार देखा जाता है कि गेहांतर में जो स्थित है
वह दूसरे गेहांतर में स्थित के द्वारा वह प्रकाशित नहीं हो सकता, व्यंग्य व्यंजक भाव नहीं हो सकता। परम अयम यो ही आंतरिक शब्द स्फोटात्मक किंबा तालवाद्य अभिघातेन उच्चरितः यो ही शब्द सच शब्द न तावद भेद अपितु तस्य व्यंजकत्वेन परिमितस्य सावयवस्य मूर्त वस्तुनः एव केनापि देश विषयेण संबंधः समान देशेन विद्यमानानां वस्तूनां समानाधिकरण व्यवहारो भवति, भिन्न देशस्थानां वस्तूनां व्यधिकरण व्यवहारो न दृश्यते। अतएव घट प्रदीप वस्तु मूर्त वस्तु तस्मात् तयोः समानाधिकरणेन सति व्यंजक भावः प्रकाश प्रकाशक भावो भवति, भिन्ने चाधिकरणे च न भवति। परम ध्वनि शब्दयोः उभयोरपि अमूर्तत्वात् अपरिच्छिन्नत्वात् केनापि देश विशेषेण संबंधो न भवति। अतो एकाधिकरण व्यधिकरणयोः वृत्तित्व संबंधस्य चर्चैव नास्ति। तस्मात् वैयधिकरणत्वमाश्रित्य उभयोः व्यंग्य व्यंजक भावस्य अनुपपत्तेः आशंका तु निर्मूला एव दृश्यते। स्थूल दृष्ट्या उभयोः हृद्देशस्थत्वे श्रोत्रदेशस्थत्वेन देशभेदत्वेपि श्रोतदेशस्थो ध्वनि वीची तरंगन्यायेन देशान्तरे व्यापनशीलत्वात् हृदय देशं प्राप्नोति। एतावता उभयोः समानाधिकरण्ये जाते घटप्रदीपयोरिव व्यंग्य व्यंजक भावः कल्पयितुं शक्यते। वस्तुतो ध्वनि शब्दयोः व्यंग्य व्यंजक भावे घट प्रदीप दृष्टान्त एव तथा उचितो नास्ति, किन्तु जल सूर्यकाद्युपमैव यः प्रतिमान भूमिः भवति। इदमत्र ध्येयं भवति वक्तुः विवक्षा प्रयत्नान् मूलाधारात् उत्थितो मारुतो नाभिदेशात् ऊर्ध्वदेशं हृदयं प्राप्य आकृत वर्ण रूप परिग्रहो नादाख्यः उपांशु जप गोचरो ज्ञान रूपः शब्द एव ऊर्ध्वं समीरितो मूर्धानम् आहत्य तत्स्थानेषु प्रत्यागत्य प्रतिहतः कृतवर्ण रूप परिग्रहो वैखरी रूपो वक्तुः श्रोतुश्च श्रुतिगोचरः श्रोत्राकाशं प्राप्य हृदय देशं प्रति निवृत्तस्तत्रत्यः शब्दम् अभिव्यञ्जयति इति शाब्दिकानां प्रक्रिया। इत्थम् आंतर शब्द एव वैयाकरण मते ब्रह्म स एव च स्फोट शब्देन व्यवह्रियते। अयम् आंतर शब्दो वैयाकरण मते ज्ञानमेव, अतो ज्ञानमेव शब्दः तत एव जगत् विवर्तते इति। ज्ञानस्य शब्दस्वरूपत्वं प्रतिपादयन्नाह आचार्य भर्तृहरि अथेदमान्तरं ज्ञानं सूक्ष्मभागात्मना स्थितं व्यक्तेः स्वस्य रूपस्य शब्दत्वेन विवर्तते इति। इदं क्रमप्राप्तं स्वतः आन्तरं सिद्धम् आन्तरं सर्वव्यक्तीनाम् अन्तःकरणे वर्तमानं प्राणिनाम् अन्तरर्थविषयकं यज्ञानं भवति तद स्वस्य रूपस्य अर्थाकार निजस्वरूपस्य व्यक्तये प्रकाशाय शब्दत्वेन विवर्तते इति तात्पर्यम्। अत्रायं भावः दृश्यते यत् ओम इत्येकाक्षरं ब्रह्म इति वृद्धिरादेचिति इत्यादि श्रुतिस्मृति प्रसिद्ध समानाधिकरण्य बलात् घट इति शब्दः, घट अर्थः, घट इति ज्ञानम् इति व्यवहार बलाच्च शब्दार्थ प्रत्ययानाम् इतरेतर तादात्म्यं सिद्धं भवति। शब्दानाम् अर्थानां च स्थूल भाव प्राक् प्रमातुः प्रयोक्तुर्वा हृदये सूक्ष्म रूपेण अवस्थितं सर्वेषाम् अज्ञेयं तत्तद् अर्थात् अभिन्नं तत्तत् शब्दात्मकं ज्ञानमेव विवक्षा प्रयत्न तरंगितं शब्द बाह्य शब्द रूपेण बाह्यार्थ रूपेण च विवर्तते इति भर्तृहरेः सिद्धान्तः। एतद् विषयकं मतं जन्मादि सूत्रे वाचस्पति मिश्रपादाः अपि आहुः चेतने हि नाम रूपे बुद्धौ आलिख्य घट इति नाम्ना कम्बुग्रीवादिना रूपेण च बाह्यं घट निष्पादयति इति। आचार्य गौतमस्यापि यत्र प्रमाणं बुद्धि सिद्धं तु तदसत् इति सूत्रयन् उत्पत्तेः प्राक् ज्ञान संकल्पात्मना स्थितस्य सत एव घटादेः उत्पत्तिरिति कथनमपि तदेव संकेतयति। किंच योगवासिष्ठेऽपि विप्र पृथिव्यादि चित्तस्थं नहि बहिस्थं कदाचन इत्यादिना चित्तवृत्त्यात्मना वस्तुजातस्य चित्तस्थत्वम् अभिहितम्। एवं प्रकारेण ज्ञानस्यैव विवर्तो बाह्य शब्दो अर्थवेति सिद्धम्।
एवं च स्वरूपात् अप्रच्युतस्य अतीन्द्रियस्य सूक्ष्म शब्दात् अभिन्नस्य आंतर्ज्ञानस्य श्रोत्रग्राह्य स्थूल शब्द भावेन बहि प्रतिभासो विवर्तयति स्पष्टं भवति। न केवलं तत्र दार्शनिकानामेव मतं, तत्र भगवान् पाणिनिः अपि आख्यातोपयोगी इति सूत्रे ज्योतिर्बीज ज्ञानानि भवन्ति इति भाष्य प्रतीकम् उपादाय प्रदीपे ज्ञानस्य शब्दत्वापत्तिरिति दर्शनमत्र भाष्यकारस्य इति कैयटपादैः स्पष्टम् अभिहितम्। इत्थं वैयाकरणमते आन्तरं ज्ञानमेव शब्दः स एव स्फोटाख्यः नित्यः एकः अखण्डः स एव ब्रह्म तदेव ब्रह्म वर्तते स एव स्फोटाख्यः। अतएव अखण्डः अयं स्फोटः किमाकारकः? तत्र वर्णस्य वर्णानां पदानां वा पृथक् भेदो नास्ति, तस्य काल्पनिकत्वात् प्रक्रिया निर्वाहकत्वात् च केवलं वैयाकरणैः तस्य पदत्वं वर्णत्वं वा अंगीक्रियते। तदाह आचार्य भर्तृैः पदेन वर्णा विद्यन्ते वर्णेषु अवयवा न च वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन। अर्थात् यथा ककारादिषु वर्णेषु अवयव विभागाः न विद्यन्ते तथैव घट इत्यादिषु घकारादि वर्ण रूपावयवाः विभागाः न विद्यन्ते। एवं वाक्यात् अखण्डबोधार्थकात् अभिन्न रूपात् भागभेद रहितात् भेद ज्ञानं कश्चन सजातीय विजातीय भेद ज्ञानेषु अन्यतममपि न विद्यते, किन्तु अत्यन्तम् अभेदं ज्ञानमेव। यद्यपि नित्यत्वात् अयं स्फोटः कालभेद रहितः वृत्तिभेद रहितश्च, तथापि स स्वव्यंजक ध्वनिर्मात्रा भेदेन स्थित भेदेन च मात्रा कालिकत्वादि काल भेदवान द्रुतादि वृत्ति भेदवान भासते। यतो हि नियमेन ध्वनि संसृष्टस्य तद रूप रुषितस्य स्फोटस्य उपलब्धिर्भवति, न तु तदरहितस्य शुद्धस्य। तथा हि यावन्मात्रा काल परिमाणो भवति प्राकृत ध्वनिः तावन्मात्रा काल परिमाणः स्फोटः उपलभ्यते। यावदेव वैकृत ध्वने स्थितिर्भवति तावदेव स्फोटस्य स्थितिः उपलभ्यते इति ध्वने अन्वय व्यतिरेकानुविधितया व्यंजक ध्वनि रूपाधेर धर्म भेदाः व्यंगे स्फोटे आरोप्यन्ते। तस्मात् तत्कृता स्फोटस्य कालभेदो वृत्तिभेदो व्यपदिश्यते। यथा नित्यस्यात्मनो न कालभेदः तथा स्फोटस्यापि इति बोध्यम्। इत्थं स्फोटस्य व्यक्त स्वरूप ज्ञाने प्रत्येकं ध्वनेः सार्थक्यं तत् कथमिति चेत् प्रतिपादयति आचार्यो भर्तृहरिः स्वकीये वाक्यपदीये प्रत्ययैरनुपाख्यैः ग्रहणानुगुणैस्तथा ध्वनि प्रकाशिते शब्दे स्वरूपम् अवधार्येति। अत्रेदं तात्पर्यं यत् आदितो अन्तं यावत् प्रत्येक मंत्राणां ज्ञानद्वारेण अनुवाकस्य पूर्णस्वरूपस्य यथा ज्ञानं तद्वत् एवं च प्रत्येक चरणवर्ति सकल पद ज्ञानद्वारेण संपूर्णस्य श्लोकस्य ज्ञानवच्च व्यक्तस्फोट स्वरूपस्य ग्रहणे उपायभूताः इदं तदिति विशिष्य निर्वक्तुम् अशक्याः स्फुटकारा मध्ये जायमानाः सहकारिणो ध्वनि प्रत्ययाः अन्ते समेत्य एक बुद्धि उपारूढ़ाः सन्तः संपूर्णं स्फोट स्वरूपम् अवग्राहयन्ति। इत्थं स्फोटात्मकस्य शब्द ब्रह्मणः ज्ञानं साधनभूतं शास्त्रमिदं व्याकरणं यतः सर्वाः प्रवृत्तयः प्रचलन्ति। अयं च आन्तरिकः स्फोटात्मकः शब्दः मध्यमा नादा विव्यङ्ग्यः। अत्रेदं बोध्यं यत् चतस्रो वाचः शब्दशास्त्रे स्वीकृताः सन्ति तत्र सर्वप्राणिनां मूलाधारस्था तत्रत्य संस्कृतेन पवनेन अभिव्यज्यमाना स्पन्दशून्या शब्द ब्रह्मरूपा अनादिनिधना या वाक् सा सैव परा इत्युच्यते। अनुपहित चितिरेवेयं वर्तते तद् यथा स्वरूप ज्योतिरेवान्तः परा वाग् अनपरायिनी इति स्मृतिवचनात् ततो नाभिपर्यन्तम् आगच्छता तेन वायुना प्रेरिता अभिव्यज्यमाना मनोगोचरी भूता पश्यन्ति इत्युच्यते। एतद् उभयमपि वाग् ब्रह्म योगिनां समाधौ
निर्विकल्पक सविकल्पक ज्ञान विषय इत्युच्यते। ततो हृदय पर्यन्तम आक्रमता तेन वायुना अभिव्यज्यमाना तत्तद अर्थवाचक स्फोट अभिव्यंजका समाश्रया स्व मात्र श्रव्या परश्रवेण श्रोत्रेण अग्राह्या सूक्ष्मा जपादो निर्ग्राह्या या वाक् सा मध्यमा इति कथ्यते। ततश्च मुखपर्यन्तम् आरोहता तेन वायुना मूर्धानम् आहत्य परावृत्य च ततः स्थानेषु अभिव्यज्यमाना परश्रोत्रेणापि ग्रहणयोग्या या वाक् सा एव वैखरी निगद्यते। तदुक्तं हि वाक्यपदीय टीकायामपि परावाङ्मूलम चक्रस्था पश्यन्ती नाभिसंस्थिता हृदयस्था मध्यमागेया वैखरी कंठदेशका इति। ध्यानं दातव्यमस्ति एतासु चतस्रिष्वपि वाक्षु स्फोट व्यंजकता उभयोर्वर्तते इति भगवतः पतंजलेर्मतम्। उक्तं हि श्रोत्रोपलब्धिर्बुद्धिर्निर्ग्राह्य प्रयोगेन अभिज्वलितः आकाशदेश शब्द इति। तत्र प्रयोगेन इति प्रतीके प्रयुज्यते इति प्रयोगो ध्वनिः तेन अभिव्यक्तः इत्यर्थः कृतः प्रदीपकृता। तेन वैखरी ध्वनिरेव संकेतः मध्यमायाः प्रयुज्यमानत्वाभावात् बुद्धि निर्ग्राह्य इत्यनेन मध्यमायाः ग्राहकत्वं व्यंजकत्वं च लभ्यते। श्री नागेश भट्टस्तु तत्र परमलघुमंजूषायां मध्यमा ध्वनेरेव व्यंजकत्वम् उक्तम्। वैखरी नादस्य भैर्यादिनादवत् निरर्थकत्वं च उक्तम्। तत्र च वैखर्या कृतो नादः परश्रवणगोचरः मध्यमया कृतो नादः स्फोट व्यंजक उच्यते इति प्रमाणतयापि तत्र कारिका उट्टङ्किता। इदमत्र सर्वथानुसन्धेयं यन् मध्यमा वागरूपः स्फोटः स खलु व्यावहारिक एव न तु तात्विकः स तु चित्शक्ति परावाक् शब्दतत्त्वा परपर्यायः तथा एव जगतः प्रक्रिया विवर्तति। अत्र महती सूक्ष्मेक्षिका दृष्टि आचार्य प्रवराणां श्री रामप्रसाद त्रिपाठी वर्याणां दृश्यते। ते कथयन्ति त्रिविधः शब्दः शाब्दिकः शाब्दिक सिद्धान्तः। अनुपहित शब्दः पराशब्दवाच्यः प्रथमः, ध्वन्युपहित स्फोट पदाभिधेयो द्वितीयः, उपाधिभूतो ध्वनिस्तृतीयः। तत्र प्रथमः अनादि निधन शब्द ब्रह्मेति निरवधिर् नित्यः, द्वितीयस्तु सावधि नित्यः इति अनित्य एव, तृतीयस्तु सुतराम अनित्यः। तत्रापि तृतीक्षण वृत्तिध्वंस प्रतियोगित्व रूपम् अनित्यं न बाह्य प्रयत्नेन इतोप्यधिक कालं स्थायित्व संभवात् इत्यादि। इत्थम् अयं स्फोटः एक एव नित्यो अखण्डो विभुश्च तथापि प्रक्रिया कल्पम् अनुसरद्भिः शाब्दिकैः अष्टौ पक्षाः उपस्थापिताः। वर्णपद वाक्य भेदेन त्रिधा, जाति व्यक्ति भेदेन षोडा, अखंड पद स्फोटः वाक्य स्फोटश्चेति। इत्थं व्याकरण वैयाकरण निकाये स्फोटस्य अस्तित्वं, स्फोटस्य चर्चा, स्फोट परंपरा अनादिकालतः प्रचलति। परञ्च कस्यापि शास्त्रस्य तत्शास्त्रस्य ये आचार्याः ये ऋषयः भवन्ति तेषां ऋषीणाम् आचार्याणां वचन रूपेण निर्देश रूपेण यदि किमपि तस्मिन् विषये प्रामाण्यं प्रमाणं नोपलभ्यते चेत् तर्हि तत् वस्तुनः प्रतिपादनं तथा कर्तव्यं न कर्तव्यं वा इति भवति चर्चा विषयः। अतएव व्याकरण निकायेपि स्फोटवाद सिद्धान्ते तावत् स्थितिः कीदृशी, तत्र कुत्र स्फोटवादस्य चर्चा उत वा तत्र किं प्रामाण्यं किम् आचार्यैः सर्वथा स्फोटवादस्य प्रत्यक्षतः नाम्ना तत्र उल्लेखो विहितः आचार्यैः उत वा संकेतमात्रेण तस्य स्फोटस्य चर्चा कृता इत्येतद् विषयम् आकलय्य यदि दृश्यते चेत् तर्हि तत्तत् शास्त्रेषु प्रमाणमपि उपलभ्यते यद स्फोटः व्याकरण संप्रदाये वैयाकरण क्षेत्रे न नूतनः
प्राचीन एव, अतः तस्मिन् विषये किमपि अहं वच्मि। स्फोट सिद्धांत स्वीकारे किं प्रामाण्यम् इति चेत् अत्रेदं वक्तव्यं यत् यद्यपि स्फोटवादः कुतः प्रारब्धः इति न तथा वक्तुं शक्यते, परम् अवङ्गस्फोटायनस्य इति सूत्रेण ज्ञायते यद् वैयाकरण सम्प्रदाये स्फोट परम्परा प्रचलिता आसीत्। अस्मिन् सूत्रे स्फोटायन शब्दस्य हरदत्तः पदमञ्जर्यां विवरणं करोति। स्फोटो अयनं परायणं यस्य सः स्फोटायनः स्फोट प्रतिपादनपरो वैयाकरणाचार्य इति। नागेशभट्टेनापि स्वकीय स्फोटवादस्य अन्ते स्फोटायन ऋषेरेव सिद्धान्त स्फोटवाद इति प्रतिपादितं। तथा हि तैः उक्तं वैयाकरण नागेशः स्फोटायन ऋषेर्मतं परिष्कृत्योक्तवांस्तेन प्रीयतां जगदीश्वरः। एतद् वादानुसारं शब्दानां नित्यत्वम् अङ्गीकृतमस्ति। किञ्च भगवान् पाणिनिः अर्थवद धातुर प्रत्यय प्रातिपदिकम् इति सूत्रेण अर्थविषयकबोधजनकत्व जनक शब्दम् उद्दिश्य यत् या प्रातिपदिक संज्ञा विहिता तत् स्फोटवादमन्तरा कथं संभवं स्यात्? शब्दे अर्थ विषयक बोध जनकत्व रूपा शक्तिः कथं तिष्ठेत यदि शब्दस्य नित्यत्वं नाङ्गीक्रियेत? एवमेव युष्मदस्मद्भ्यां ङशो ङस ङशो असिति सूत्रे अशः षित्करणं सर्वे सर्वपदादेशा दाक्षीपुत्रस्य पाणिनेः एकदेश विकारे हि नित्यत्वं नोपपद्यते इत्यस्याः परिभाषायाः ज्ञापकम्। एतेनापि शब्दानां नित्यत्वम् आयातीति। अन्यच्च तदशिष्यं संज्ञा प्रमाणत्वात् प्रशोदरादीनि यथोपदिष्टम् इत्यादिभिः सूत्रैरपि पाणिनिना शब्दस्य नित्यत्वं स्पष्टमेव उक्तम्। किञ्च सिद्धे शब्दार्थ सम्बन्धे इति वार्तिके शब्दस्य सिद्धत्वं नित्यत्वं वदता श्री कात्यायनेनापि स्फोटात्मा शब्दः सुष्ठु स्वीकृतः। अत्र शब्द शब्दः स्फोट रूपे अर्थ एव, अन्यथा शब्दस्य नित्यत्वं सिद्धत्वं कथम् उक्तं स्यात्? एवमेव शब्देनार्थगते अर्थस्य असंभवात् तद्वाचिनः संज्ञा प्रतिषेधार्थं स्वरूपवचनं न वा शब्द पूर्वको ह्यर्थे सम्प्रत्ययस्तस्मात् अर्थनिवृत्तिः इति वार्तिकद्वयेनापि स्फोटवादः सम्यक् समर्थितः। अत्रैव प्रणम्याः सन्ति श्री रामप्रसाद त्रिपाठी आचार्याः। तैः स्वविरचिते पाणिनि व्याकरणे प्रमाण समीक्षायां 32 संख्याकाः स्फोटाः संकेतिताः। अस्तु, एतेषु बहुविध स्फोटेषु वाक्यस्फोटे विशेषतः भगवतो पाणिनेः सम्मतिर्दृश्यते। तथा हि पाणिनि शब्दपदेन वाक्यस्फोटं स्मरन्नाह स्वं रूपं शब्दस्या शब्दसंज्ञा इति सूत्रे। अत्र स्वशब्दः आत्मीयवाची अर्थं वदति, रूपशब्दस्य स्वरूपम् इत्युभयं बोध्यम्, अर्थात् अर्थविशिष्टं रूपं शब्दस्य बोध्यमिति सूत्रार्थो वर्तते। एवं अर्थे जाते अर्थविशिष्टस्य रूपस्य शब्दो बोधकः इत्यर्थात् आयति। आयात् अत्र चैतत् विशिष्ट निरूपिता शक्ति शब्दे आवश्यकी इति शक्त्याश्रयत्वानुपपत्त्या शब्दस्य स्फोट रूपता सूत्राकाराभिमता लभ्यते। किंच वचो अशब्द संज्ञायाम् इत्यनेन शब्दस्वरूपे अर्थे वाक्यशब्दं कुत्व घटितं व्युत्पादयन्त्याचार्याः तेन वाक्यस्यैव मुख्यत्वं शब्दत्वं पदस्य वर्णस्य आरोपितं तदिति। किंच आविष्कारात् शब्दधातोः बाहुल्कात् करणे घय प्रत्ययेन कर्तरि अच प्रत्ययेन वा शब्द्यते आविष्क्रियते प्रकाश्यते स्वार्थो येन स इत्यस्मिन् शब्दयति प्रकाशयति स्वार्थं य स इत्यस्मिन् वा विग्रहे निष्पन्नोऽयं शब्दः प्रकाशनं प्रकाशकं वा अर्थं संदिशति। तत्रैव शब्द्यते ध्वनिना प्रकाश्यति इति कर्म घयपि तन्त्रेण स्वीक्रियते तदा पूर्णतः स्फोट पदस्य तुल्यार्थता दृश्यते। अत्र तत्र निराकांक्षार्थ प्रतिपत्तिरेव लोक व्यवहार साधिकेति तादृशार्थं प्रतिपत्ति जनकतया वाक्यमेव मुख्यः शब्दः स्फोटो वा इत्यवधेयम्। इदं च स्फोटतत्त्वं निरावरण सावरण भेदेनापि निरूपाधिक सोपाधिक भेदेनापि द्विविधं वक्तुं शक्यते। निरावरणं निरूपाधिकं वा पराख्य चित्शक्ति रूपं, सावरणं पश्यन्ति मध्यमादि रूपं प्रसिद्धमेवीति त्रिपाठी महाशयानाम् अभिमतम्। अस्तु, स्फोटस्य अंगीकारे को हेतुः इति जिज्ञासायामपि किमपि अवधेयम्।
तत्र ये वैयाकरणाः नैयायिकाः सन्ति ते जानन्त्येव शाब्दबोध प्रक्रियायां यत् श्रावण प्रत्यक्ष विषयतावच्छेदक धर्मावच्छिन्नैः कैश्चिदेव भवति शाब्दबोधः नापरैः। कथमिति चेत् तत्पदजन्य तदर्थ विषयक शाब्द बुद्धित्वावच्छिन्नं प्रति तत्पदनिष्ठ वृत्तिज्ञानाधीन तदर्थ विषयकोपस्थितिः कारणमिति कार्य कारण भावो निश्चीयते। अतएव घटपद श्रुतवतो जनस्य एक संबंधि ज्ञान विधेय आकाश स्मरणे न भवति तद विषयकः शाब्दबोधः तदुपस्थितेः वृत्तिजन्यत्वाभावः। केयं वृत्तिरिति चेत् शाब्दबोधानुकूल पदार्थ ज्ञान जनक ज्ञान विषयः पद पदार्थयोः संबंध विशेष एव वृत्तिः। स पद पदार्थयोः संबंध विशेषः कः इति चेत् तादात्म्य संबंध रूपैव पद पदार्थयोः शक्ति इति। तादात्म्यन्नाम तदभिन्नत्वे सति तदभेदेन प्रतीयमानत्वमेव। तत्र शब्दस्यार्थे भेदो वास्तवः अभेदो आरोपितः इति न भेदाभेदयोः एकत्र विरोधः। ध्वनितं च एतत् वाक्यपदीय टीकायां बुद्ध्या गृहीतार्थ प्रतिपादनाय शब्द प्रयोगादर्थः शब्दस्य निमित्तं कार्यकारणयोश्च अभेदाध्यवसायात् सोऽयम् इति प्रतीयमानं तादात्म्यम् इत्युक्त्या। अत्र कार्यकारणयोश्च अभेदाध्यवसायात् इति कथनेन अभेदांशस्य अध्यस्तत्वं बोध्यते। तद्यथोक्तं लघुमञ्जूषायां श्रीमता नागेशभट्टेन तत्र भेदस्य उद्भूतत्व विवक्षया अस्यार्थस्य अयं शब्दो वाचकः इत्यादिभिर्भेदेन व्यवहारः। एवं वाक्यार्थबोधे तदपजन्य वृत्ति विशिष्टस्य कारणत्वे वृत्त्याश्रयः कः इति जिज्ञासायां स्फोट एव तद्गृहान् स्फोट एव तत्र साधनं वैयाकरणानां सिद्धान्त एव मन्ये उचितं प्रतिभाति। कथमिति चेत् स्फोटस्यैव नित्यत्वात्। शब्दानाम् अनित्यत्ववादिनां मते किंच वर्ण नित्यतावादिनां मते शब्दानां शक्त्याश्रयत्वं न सिद्ध्येत। तथा हि शब्दानित्यत्ववादिनां किं पुनरिदं पदं किंच वाक्यम् इति जिज्ञासायां वर्णसमूहः पदसमूहो वाक्यम् इति कथनं न संगच्छेत। यतो हि न हि वर्णानां योगपद्यं येन साक्षात्कारो जायेत पदस्य वाक्यस्य वा न च क्रमभाविनां वर्णानां संस्कारद्वारा कार्यकर्तृत्वं संभवम्। यथा क्रमोत्पन्नाः अपि प्रत्येकं ग्रासः समुत्पादिताः तृप्तिम् उत्पादयन्ति एकस्मिन्नपि ग्रासे ह्रियमाणे न भवति तादृशी तृप्तिः। अतः समस्ता एव ग्रासाः तृप्तेः कारणं न च युगपत् प्रयुज्यन्ते समस्तास्ते। एवं क्रमवर्तिनोऽपि वर्णाः एवार्थाविधायिनो भविष्यन्ति। एवञ्च अनित्याः शब्दाः शब्दन्यायेन पदवाक्य प्रत्यक्षं कुर्वाणाः वाचकताम् उपयान्ति। ते कथयन्ति एवमेव अर्थबोधे जाते स्फोटस्य किं तावत् स्वरूपं कथं तावत् स्फोट स्वीकर्तव्येति। परम एतत् कथनं न मनोरमं प्रतिभाति। यतो हि भवति अत्र जिज्ञासा यत् घटपदं कम्बुग्रीवादि व्यक्तिवाचकं तत्र प्रत्येकं वर्णस्य वाचकत्वं समुदितस्य वा। तत्र न तावत् प्रथमः यतो हि एकैकवर्णस्य आकर्णेन अर्थप्रतीतेः अनुत्पादनात् यदि कथंचित् जायतामपि अर्थप्रतीतिः तदा एकेनैव वर्णेन कार्ये सिद्धे द्वितीयादिवर्णोच्चारण वैयर्थ्यापत्तेः। न द्वितीयस्तावत् उच्चरित प्रध्वंसितस्य नैयायिकाभिमतस्य वर्णेषु सत्त्वेन तेषां योगपद्यस्य असंभवेन पदस्य वाक्यस्य वा चिन्तनमेव दुस्सकं स्यात्। न चात्र एवमपि वक्तव्यं यत् पूर्ववर्णस्थिति काले द्वितीयवर्णोत्पत्तिरिति तेषां योगपद्यं सूपपादनीयमेवेति। यावद्गकारे वाक् वर्तते न च तावदौकारे इत्यभियुक्त्योक्त्या पूर्ववर्णनाशोत्तरं यत्नान्तरेण द्वितीयवर्णोत्पत्त्या तेषां योगपद्यं कथमपि न संभवम्। यदि चात्रोच्यते अर्थज्ञानोत्पत्तौ सहकारित्वं पूर्ववर्णानां भविष्यति इति तदपि न समीचीनम् अविद्यमानानां सहकारित्वानुपपत्तेः। इत्थं गकारादिभिर्वर्णैर्व्यवहारो नोपपद्यति इति स्पष्टम् अवगम्यते। अतएव परः सन्निकर्षः संहिता इति सूत्रे पौर्वापर्यम् अकाल व्यवेतम् इति न्यासमधिकृत्य भाष्यकृता संकितम्। संहिता चेत् पूर्वापराभावात् संहिता संज्ञा न प्राप्नोति। न हि वर्णानां पूर्वापर्यम् अस्ति
किं कारणम् एकवर्ण वर्तितत्वाद् वाचः उच्चरित प्रध्वंसितत्वाच्च वर्णानाम् एकैकवर्ण वर्तनी वाक् न दो युगपद उच्चार्यते गौरिति गकारे यावद् वाग् वर्तते न औकारे न विसर्जनीये यावदौकारे न गकारे न विसर्जनीये यावद् विसर्जनीये न गकारे न औकारे उच्चरित प्रध्वंसितत्वात् उच्चरित प्रध्वंसिनः खल्वपि वर्णाः उच्चरितः प्रध्वस्तः अथापरः प्रयुज्यते न वर्णो वर्णस्य सहायः इति युगपद उपस्थितानां घटपदादीनां दैशिकं पौर्वापर्यं तु दृष्टम् वर्णास्तु एकैकशः उपलभ्यमानाः योगपद्येन असन्निधानात् कथं पौर्वापर्यम् अश्नुवीरन् तथा च इको यणचि इत्यादि शास्त्रैर्विधीयमानानां संहिताकार्याणामपि तत्र हानिः स्यात् तत्कार्यमपि असम्भवम् एव यतो हि कालिकस्य दैशिकस्य वा पौर्वापर्यस्य अयोगात् पूर्वपरयोः वर्णयोः युगपत् स्थित्यभावात् तद्वर्णध्वंसानन्तरम् अपरो वर्णः प्रयुज्यते तावतापि स पौर्वापर्यादि व्यवहारो न वर्णान्तरस्य सहायो भवितुमर्हति परश्रोत्र ग्रहण योग्याकारादयो वर्णाः कण्ठताल्वाद्यभिघातेन कण्ठादिषु अष्टसु स्थानेषु उत्पद्यन्ते नश्यन्ति च अतो वर्णानां युगपद उत्पत्तेः स्थितेश्च अभावात् संहिता संज्ञा विधानं तन्निमित्तक यनादि कार्य विधानं च न संघटेते एवं च गकारोकार विसर्गादि रूपानां वर्णानां नित्यत्व प्रतिपादनं न युक्तम् एतद् भाष्य विरोधात् अनुभव विरोधाच्च किंच शब्दार्थ प्रत्ययानाम् इत्यादि योगसूत्र व्याख्यावसरे पातंजल भाष्येपि भगवता व्यासेन वागिन्द्रियं वर्णेष्व एव अर्थवत् इत्यादिना वैखरी वाचो जन्यत्व प्रतिपादनाच्च ततो भाष्यकृता एवं तत्र सिद्धान्तितः एवं तर्हि बुद्धौ कृत्वा सर्वाश्चेष्टा कर्ताधीरस्तन्वनीति शब्देनार्थान् दृष्ट्वा बुद्धौ कुर्यात् पौर्वापर्यम् बुद्धि विषयमेव शब्दानां पौर्वापर्यम् इह य एष मनुष्यः प्रेक्षापूर्वकारी भवति स पश्यति अस्मिन्नेव अर्थे शब्दः प्रयोक्तव्यः अस्ति तावन् शब्दे अयं तावद् वर्णः ततो अयम् इति अस्येदं तात्पर्यं बुद्धिस्थे कण्ठताल्वाद्यभिघात व्यापारजन्या वर्णरूपा सर्वाश्चेष्टा प्रतिबिम्बिता कृत्वा बुद्धिस्थे शब्दे अयं पूर्वः अयं परः इति व्याकरण शास्त्रस्य शास्त्र प्रक्रिया निर्वाहकं पौर्वापर्यं कर्तव्य इति तस्यैव वाचकत्वं स्वीकर्तव्यम् यद्यपि वर्णानां क्रमिकत्वान् नस्वरत्वाच्च न प्रतिबिंब समर्पकत्वं तथा तत्संस्काराणां तत्समर्पकत्वान् न दोष इति इत्थं शक्त्याश्रयत्वेन स्फोटः अंगीकार्य एव इत्थं मीमांसक रीत्यापि वर्णानां नित्यत्वेपि तेषां सत्तया प्रत्यायकत्वे सर्वदैवार्थ प्रतीत्यापत्तिः धूमादीनामिव गृहीतानामेव प्रत्यायकत्वं वाच्यं ग्रहणं च तेषां प्रयत्नस्थानकरणैः क्रमेण उच्चारितानामेवेति तद्हेतूनां विनाशात् तदुच्चारणस्यापि नाशे जाते वर्णानां सामस्त्यं वक्तुम् अशक्यमेव किंच यदि उच्यते अत्र पूर्ववर्णजाः शब्दाः शब्दजन्यायेन चरमवर्ण प्रत्यक्षपर्यन्तं जायमाना एव सन्ति न प्रत्यक्षानुपपत्तिरिति तत्कथनमपि अयुक्तमेव यतो हि न्यायमञ्जर्यां शब्दः शब्दान्तरं सूत इति तावद् अलौकिकं कार्यकारणभावो हि न दृष्टस्तेषु बुद्धिवत् शब्दान्तराणि कुर्वन्तः कथं च विरमन्ति ते न हि वेगक्षयस्तेषां मरुतामिव कल्पते इत्युक्तदिशा वीचितरङ्गन्यायस्य शब्दन्यायस्य च पराहतत्वात् एवञ्च संस्कारवशात् अव्यवहितोत्तरत्व संबंधेन शब्दन्यायेन च पद प्रत्यक्षोपपादनं सर्वथा अशक्यमेव प्रतिभाति एवञ्च पदस्य असंभवेन तस्य शक्त्याश्रयत्वं नोपपद्यते अविद्यमानस्य च शक्त्यस्याश्रयत्वे सति नष्टो घटो जलवान् इति अपि आपद्येत किंच वर्णानाम् अनित्यत्वे सोऽयं गकारः इति प्रत्यभिज्ञा अपि नैव जायेत अनुभव सिद्धा चेयं प्रतिज्ञा भवति अतएव कस्मिंश्चित् लोके चैत्रेण पठिते अनेन उच्चारितो दशकृतो गकारः इति लोकव्यवहारो न तु दशगकारः उच्चारितः इति व्यवहारः प्रचलति न चात्र इदं वक्तव्यं यत् उक्त प्रत्यभिज्ञया जाति विषयिनी
सोऽयं गकार इत्यस्यैव तदेवेदं गत्वम् इत्यभिप्रायो वाच्यः गत्वावच्छिन्न प्रतियोगिता भेदाभाव एव तत्तात्पर्यमिति चेत् द्वयोर्घटयोरपि सोऽयं घटः इति प्रत्यभिज्ञापत्तेः तत्रापि घटत्वजातेः एकत्वात्। किंच वर्णानाम् अस्थिरत्वे एकं पदम् एकम् इदं वाक्यम् इत्यादयः सर्वे अनुभवसिद्ध व्यवहाराः भज्येरन्। एवञ्च वर्णानाम् अनित्यत्वं प्रत्यय हेतुत्वं च सर्वथैव असंगतम् इत्याकलय्य वैयाकरणाः स्फोटवादं स्वीकुर्वन्ति। इत्थं वैयाकरण सिद्धान्ते स्फोट सिद्धान्तः नित्य शब्दवाचकः स एव ब्रह्म तस्यैव इदं जगत् विवर्तभूतं प्रतिभाति। तद ब्रह्म स्वरूपं प्रतिपादयितुं शब्द ब्रह्म प्रतिपादयितुं आचार्य भर्तृहरि अनादिनिधनं ब्रह्म शब्द तत्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति सिद्धान्ततया प्रतिपादितम्। इत्थं स्फोट विषये विभिन्नेषु शास्त्रेषु जानन्ति वैयाकरणाः दार्शनिकाः आचार्याः तत्तत् सिद्धान्तभूताः। अतः शब्दस्य नित्यत्व पक्षे एवं विचारस्तु अस्त्येव। संक्षेपेण इदं वक्तुं शक्यते यत् ज्ञानम् एव शब्दत्वेन यदा स्वीक्रियते अस्माभिः स एव ज्ञानप्रकाशरूपः अन्तरस्थः बाह्यरूपेण घटपटादि विषयं बोधयति तेनैव जगतः प्रक्रिया प्रचलति। अतएव शब्द संसारः प्रचलति। अस्मिन् शब्द संसारे शब्द साधुत्व साधकं यत् शास्त्रं तस्य शास्त्रस्य नित्यत्वं तद शब्दस्य नित्यत्वम् अस्माभिः अङ्गीकर्तव्यमेव इत्येव संक्षेपेण शास्त्र सिद्धांत समाकलय्य भवतां समक्षं किमपि मया अवहितं। तत्र शास्त्रदिशा यद्यपि मया पूर्वं चिन्तितं हिंदी भाषायामपि वक्तव्यं मध्ये संस्कृत भाषायामपि कुत्रापि किं भवति शास्त्र शब्द प्रक्रिया तथा भवति यद् हिंदी भाषायां तथा वक्तुम् असमर्थत्वात् अथवा च वाक् दिशा तस्य व्याख्याकरणे असक्तत्वाच्च परिभाषा शब्दत्वाच्च संस्कृत भाषायामपि व्यवहारः अस्माभिः कृतः। वयम् अद्य कृतज्ञाः स्मः। भवन्तः सर्वेपि मम व्याख्यानं श्रुतवन्तः। एतादृशे कार्यक्रमे सर्वेषां सहयोगः अपेक्षितः। अतः निवेद्यन्ते अन्येपि आचार्याः एतादृशी शास्त्रचर्चा यदि भवेत् तर्हि अस्माकं समेषां कल्याणं संस्कृतशास्त्रस्य कल्याणम् इत्येव उक्त्वा सर्वेभ्यः नमो वाचं विसृज्य स्वकीयां वाचम् अत्रैव उपसंहरामि। नमो नमः।